मित्रों, पवित्र श्रावण मास शुरू थई गयो छे અને શ્રાવણ માસ જેટલો શંકર ભગવાનનો એટલો જ કૃષ્ણ ભગવાનનો, તો ચાલો આપણે કૃષ્ણ ભગવાનના મોઢે જ ગવાય ગીતાજીના 12મો અધ્યાય ભક્તિ યોગનું શ્રવણ કરીએ। ઓમ શ્રી પરમાત્મને નમઃ। શ્રીમદ્ ભગવદ્ ગીતા अथ द्वादशोऽध्यायः। अर्जुन उवाच, एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते, ये चाप्यक्षरम् अव्यक्तं तेषां के योगवित्तमाः। श्री भगवान उवाच, मय्यावेश्य मनो ये मान् नित्ययुक्ता उपासते, श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरम निर्देश्यम् अव्यक्तं पर्युपासते, सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं, संयमेन्द्रियग्रामं सर्वत्र समबुद्धयः, ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम्, अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः, अनन्येनैव योगेन मान्ध्यायन्त उपासते, तेषामहं समुद्धर्ता मृत्यु संसार सागरात्, भवामि न चिरात् पार्थ मय्यावेशित चेतसाम्। मय्येव मन आदत्स्व मयि बुद्धिं निवेशय, निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम्, अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव, मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः, सर्वकर्म फलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासाज् ज्ञानाध्यानं विशिष्यते, ध्यानकर्म फलत्यागस्त्यागाच्छान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रे करुण एव च, निर्ममो निरहङ्कारः समदुःखसुखक्षमी। सन्तुष्टस्ततं योगी यतात्मा दृढनिश्चयः, मय्यर्पितमनोबुद्धिर्यो मद्भक्तः स मे प्रियः। यस्मान्नोद्विजते लोको लोकान्नोद्विजते च यः, हर्षामर्षभयोद्वेगैर्मुक्तो यस्स च मे प्रियः। अनपेक्षशुचिर्दक्ष उदासीनो गतव्यथः, सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः। यो न रष्यति न द्वेष्टि न शोचति न काङ्क्षति, शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः। समशत्रौ च मित्रे च तथा मानापमानयोः, शीतोष्ण सुख दुःखेषु समसङ्ग विवर्जितः। तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित्, अनिकेतस्थिरमतिर्भक्तिमान्मे प्रियो नरः। ये तु धर्म्यामुतमिदं यथोक्तं पर्युपासते, श्रद्धधानामतपरमा भक्तास्तेतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीता
सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः श्रीकृष्णार्पणमस्तु। जय श्री कृष्ण, जय गीता।